नमः। ओम गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वरा गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः। ओम त्वमेव माताश्च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देव। ओम कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः। धृतराष्ट्रोवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतजुजुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जयः। ओम श्री परमात्मने नमः। अथ पञ्चदशोऽध्यायः। श्रीभगवान् उवाच ऊर्ध्वमूलमधःशाखमस्वस्थं प्राहुरभयं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधस्त्वप्रसुतस्य शाखा गुणप्रबुधा विषयप्रबाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चार्दि न च सम्प्रतिष्ठा अस्वस्थमेनं सुविरूढमूलं असङ्गशस्त्रेण दृढेन छिद्वा ततः पदं तत्पर्यमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः त्वमेव चाद्यं पुरुषं प्रपद्ये जतः प्रभृति प्रसुता पुराणी निर्मानमोहाजितसङ्गदोषाध्यात्मनित्या विनिर्भूतकामः द्वन्द्वैर्विमुक्ताः सुखदुःखसङ्गैः गच्छन्तः मूढा पदमम्बयं तत् न तद्भासयते सुज्जनः शशाङ्कनपावकः यद्गत्वा निवर्तन्ते तद्धामं परमं मम ममैवांसो जीवलोके जीवभूतः सनातनः मनसष्टानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वेतानि सञ्जाति वायुर्गन्धानि वासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जनं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैन पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त चेतसः यदादित्यं गतं तेजो जगद्भासयते अखिलं यच्चन्द्रमसि चाग्नो ततो जो विधिमामकं गामविश्य च भूतानि धारयाम्यहमोजसा पुष्पामि चौषधि सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणपानसमायुक्तं पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्णो मतः स्मृतिज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदन्तकृद्वेदविदेव चाहं द्वाभिमो पुरुषलोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कुटश्चाक्षर उच्यते उत्तमपुरुषश्चैन परमात्मेत्युदाहृतः जो लोकत्रयमाविश्य बिभर्तव्य ईश्वरः यस्मात्क्षरमतीतोऽहमक्षरात् चोत्तमः अतस्मिन् लोके वेदे च प्रथितः पुरुषोत्तमः जो मामेवं समूढः जानाति पुरुषोत्तमं स सर्वविभजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुक्तं मया नघः एतद्बुद्ध्वा बुद्धिमान् कृतकृत्यश्च भारतः। ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगे नाम पञ्चदशोऽध्यायः। भीमस्य पुराणभङ्गे मनरोऽपि मतिभ्रमः यदि शुद्धमशुद्धं वा मम दोषः न विद्यते। ओम श्रीकृष्णार्पणमस्तु। ओम श्रीकृष्णार्पणमस्तु।